पूरा वीडियो आप लोग ज़रूर देखें। इतना भव्य तरीके से इंद्र पूजा मनाया जाता है कि आपका दिल खुश हो जाएगा। नाथ मङ्गलाय तनोहरः। अथ पवित्रीकरणं वा। ॐ पुनन्तु मा देवजनाः, पुनन्तु मनसा धियः, पुनन्तु विश्वा भूतानि जातवेदः, पुनीहि माम्। ॐ अपवित्रः पवित्रो वासवावस्ताङ्गतो विवायः स्मरेण पुण्डरीकाक्षं स्ववास्याभ्यन्तर शुचिः। ॐ पुण्डरीकाक्ष पुनातु, ॐ पुण्डरीकाक्ष। सेवितं गविभगम्भो फलचारुभक्षण वासुतं शोकविनाशकारकं नमः। भगवान्। ध्यायामि, चिन्तयामि, पूजयामि। ध्यानार्थे ध्यान पुष्पं समर्पयामि। एतानि सर्वोपचारार्थे गन्धाक्षत पुष्पाणि समर्पयामि। साङ्ग सायुध स्ववाहन स्वपरिवार सर्वेभ्यो आवाहित प्रतिष्ठित पूजित देवी देवता। इंद्र महाआरती में भाग ली, पुण्य के भागी बनी। भ्रमा भ्रमन्निलिम्पनिर्झरेऽपि धग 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 ज्वल ललाट चन्द्रमा धराधरेन्द्र। कितना का एक है? 80।